ॐ नमो भगवते वासुदेवाय। हरिः ॐ श्रीगुरुभ्यो नमः। श्रीकृष्णाय नमः। नारायणं सुरगुरुं जगदेकनाथं भक्तप्रियं सकललोकनमस्कृतं च त्रैगुण्यवर्जितमजं विभुमाद्यमीशं वन्दे भवघ्नम् अमरासुरसिद्धवन्द्यं नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेद् वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वादात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगदा अजाट्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। व्यासाय भवनाशाय श्रीशाय गुणराशये हृद्याय शुद्धविद्याय मध्वाय च नमो नमः। पूज्याय राघवेन्द्राय सत्यधर्मरदाय च भजतां कल्पवृक्षाय नमतां कामधेनवे दुर्वादिध्वां तरवये वैष्णवे देवदेन्दवे श्रीराघवेन्द्रगुरवे नमोऽत्यन्तदयाळवे। श्रीकृष्णपूजार्पितचित्तवृत्तिं विरक्तचूडामणिमिन्दुशान्तम् आनन्दसद्भक्तप्रियं ममापि सुगुणेन्द्रतीर्थं परमाश्रितोऽहम्। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन कृतितां पुराणमुन्नां मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्ददामि भगवद्गीते भवद्वेषिणीम् नमोऽस्तु देवास विशालबुद्धे पुल्लारविन्दाय पत्रनेत्र येन त्वया भारततैलपूर्ण प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नपारिजाताय स्तोत्रवैत्रेयपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सर्गोपनिषदो गावो प्रोक्ता गोपालनन्दनः पार्थो स्वत्सुधीर्भोक्ता दुग्धं गीतामृतं भवत् वसुदेवसुतं देवं कंसचारूणमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं भीष्मद्रोणतडा जयद्रथजला कान्तारनीलोत्पला शल्यग्रागवती कृपेण वगने कर्णेन वेलाकुला अश्वत्थामभिकर्णकोरमकरा दुर्योधनावर्तिनीं सोतीर्णा खलु पाण्डवैरणमधी कैवर्तककेशवा पाराशर्यवच सरोजममलं गीतार्थगन्धोत्सडं नानाज्ञानककेसरं करिकथा सम्बोधना बोधितं लोके सज्जनषट्पदैरहरः पीयमानं मुधा भूयाद्भारतपङ्कजं कलिमल नग्धं श्रेयसे मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवम् यं ब्रह्मा वरुणेन्द्ररुद्रमरुदर्तुन्वन्ति दिव्यस्तवैः वेदे साङ्गपदक्रमोपनिषदेर्गायन्ति यं सामकाकं ध्यानावस्थिततत्यतेन मनसा पश्यन्ति यं योगिनो यस्यादं न विदुःसुरासुरगणा देवाय तस्मै नमः। ॐ श्री परमात्मने नमः। अध द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता ये भक्ता त्वां पर्युपासते ये चाप्यक्षरम् अव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः। एतच्चरम् अनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमच्छिन्त्या गूढस्थम् अजलं ध्रुवम् सन्नियेन्द्रियग्राम सन्नियम् इन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते तद्रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम्
अव्यक्ता हि यदुर्दुःखं देहवद्भिरव्याप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्यु संसारसागरात् भवामि न चिरात् पार्तां मय्यावेशितचेतसाम् मय्येव मन आधस्त्वा मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अद ऊर्ध्वं न संशयः अदचित्तं समादातुं न शक्नोषि मयि अभ्यासयोगेन तदो मां निच्चाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थम् अपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अदैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यदात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात्मकर्मफलत्यागः त्यागाच्छान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यदात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तसमे प्रियः यस्मान्नो द्विजते लोको लोको नो द्विजते च हर्ष अमर्ष अभयो द्वैगैर्मुक्तो यः स च मे प्रियः अनपेक्षः शुचिर्दक्षः उदासीनो गदव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः समे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभ अशुभपरित्यागी भक्तिमान् यः स मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णः सुखदुःखेषु समः सङ्गविवर्जितः तुल्यनिन्दास्तु तद्धिर्मौनि सन्तुष्टो येन केनचित् अनिकेतस्थिरम् अदिर्भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं यदोक्तं पर्युपासते श्रद्धाना मत्परमाः भक्तास्तेतीव मे प्रियाः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः समाप्तः ॐ पूर्णमदः पूर्णमिदं पूर्णाद् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ श्रीकृष्णार्पणमस्तु